ब्रह्मलोके च ये सर्पा शेषनागा पुरोगमा नमोऽस्तु तेभ्यः सुप्रीता प्रसन्ना सन्तु मे सदा। विष्णुलोके च ये सर्पा वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीता प्रसन्ना सन्तु मे सदा। रुद्रलोके च ये सर्पा तक्षक प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीता प्रसन्ना सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिता नमोऽस्तु तेभ्यः सुप्रीता प्रसन्ना सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्तिकेनाभिरक्षिता नमोऽस्तु तेभ्यः सुप्रीता प्रसन्ना सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्तिकेनाभिरक्षिता नमोऽस्तु तेभ्यः सुप्रीता प्रसन्ना सन्तु मे सदा। नमोऽस्तु तेभ्यः सुप्रीता प्रसन्ना सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्या समाश्रिता नमोऽस्तु तेभ्यः सुप्रीता प्रसन्ना सन्तु मे सदा। ये सर्पा पर्वतेषु धारिसन्धिषु संस्थिता नमोऽस्तु तेभ्यः सुप्रीता प्रसन्ना सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पा प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीता प्रसन्ना सन्तु मे सदा। पृथिव्यां चैव ये सर्पा बिलसंस्थिता नमोऽस्तु तेभ्यः सुप्रीता प्रसन्ना सन्तु मे सदा। रसातले च ये सर्पा अनन्तादिमहाबला नमोऽस्तु तेभ्यः सुप्रीता प्रसन्ना सन्तु मे सदा। इति नागस्तोत्रम् सम्पूर्णम्।